ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षट्त्रिंशत्तमं दशकं परशुरामावतारवर्णनम्। अत्रेः पुत्रतया पुरा त्वमनुसूयायां हि दत्ताभिदः जातः शिष्यनुबन्धतन्त्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददितः स्वेनैव चान्ते वधम्। सत्यं कर्तुमथार्जुनस्य च वरं तच्चक्तिमात्रानतं ब्रह्मद्वेषि तदा किल नृपकुलं हन्तुं च भूमेर्भरम्। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम्। लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातितसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान्। पित्रा मातृमुदे प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्ततनुजच्छेदी महास्त्रादिकं प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम्। आख्येटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिप्राणक्षेपसरोषगोहतचमूचक्रेण वत्सो हृतः शुक्रो जीविततातवाक्यचलितक्रोधोऽथ सख्या समं बिभ्रद्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भैर्वत्समदाशुषिं क्षितिपतौ सम्प्रास्तुथाः सङ्गरम्। पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महा सेनानीभिरनेकमित्थं
वक्त्रनिवहैर्व्याजृम्भितायोधनः सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्यात्करः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापदत् हयः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहु सहस्रमुख बहुशस्त्रास्त्रन्निरुन्धन्नमुं चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तञ्चितसर्वतोषभवधीः सोगात्परन्ते पदम् भूयो मर्षितहेहयात्मजगणैस्ताते हते रेणुकाम् आज्ञानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुहक्षत्रियान् दिक्चक्रेषु कुटारयन् विशिखयन् निक्षत्रियां मेदिनीं तातो जीवनकृन्नृपालककुलं त्रिसप्तकृत्वोजयन् सन्तर्प्यातसमन्तपञ्चकमहा रक्तहृदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुन्निहनिष्यतीति शमितो युधात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूपृतितपस्तन्वन् पुनर्मज्जितां गोकर्णावधिसागरेण धरणीं दृष्ट्वार्थितस्तापसैः ध्यातेश्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्यो धृतकेरलो भृगुपते आतेश संरक्ष माम् इति श्रीमन्नारायणीये परशुरामावतारवर्णनं नाम षट्त्रिंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।